अथ चतुर्दशोऽध्यायः। हरिः ओम्। ध्रुवक्षेत्रध्रुवयो निर्ध्रुवासिध्रुवञ्जो निमासीद साधुयाम् उख्यस्य केतुं प्रथमं जुखाणाश्विनाध्वर्जु साधयतामिह त्वा कुलायिनी घृतवती पुरन्धिः स्योने सीदसदने पृथिव्याः अभित्वा रुद्राभ्वसवो गृह्णन्त्विमा ब्रह्मपीपिः सौभगायाश्विनाध्वर्जु साधयतामिह त्वाम् स्वैर्दक्षैर्दक्षपीते हसीददेवानाग्गुसुम्ने बृहते रणाय पीते वैधिसूनव आसुषे वास्वावेशातन्वा संविशश्वाश्विनाध्वर्जु साधयतामिह त्वाम् पृथिव्याः पुरीखमस्यप्सो नाम तान्द्वा विश्वे अभिगृह्णन्तु देवाः स्तोमपृष्ठा घृतवती हसीद प्रजावदस्मे द्रविणा यजस्वाश्विनाध्वर्जु साधयतामिह त्वाम् अदित्यास्त्वा पृष्ठे साधयाम्यन्तरिक्षस्य धर्त्रीं विष्टम्भनीन्दिशा मधिपत्नीं भुवनानाम् ऊर्मिर्द्रप्सो अपामसि विश्वकर्माधरेखिरश्विनाध्वर्जु साधयतामिह त्वाम् शुक्रश्च शुचिश्चग्रैक्ष्मावृतु अग्नेरन्तःश्लेखोऽसि कल्पे तान्द्या वा पृथिवी कल्पन्तामाप ओखदयः कल्पन्तामग्नयः पृथङ् मम ज्येष्ठ्याय सव्रताः जे अग्नयः समनसोऽन्तराद्या वा पृथिवी इमे ग्रैक्ष्मावृतु अभिकल्पमाना इन्द्रमिव देवा अभिसंविशन्तु तया देवतयाङ्गिरसवध्रुवे सीदतम् सजूर्ऋतुभिः सजूर्विधाभिः सजूर्देवैः सजूर्देवैर्भयो नादैरग्नयित्वा वैश्वानरायाश्विनाध्वर्जु साधयतामिह त्वा सजूर्ऋतुभिः सजूर्विधाभिः सजूर्वसुभिः सजूर्देवैर्भयो नादैरग्नयित्वा वैश्वानरायाश्विनाध्वर्जु साधयतामिह त्वा सजूर्ऋतुभिः सजूर्विधाभिः सजूरुद्रैः सजूर्देवैर्भयो नादैरग्नयित्वा वैश्वानरायाश्विनाध्वर्जु साधयतामिह त्वा सजूर्ऋतुभिः सजूर्विधाभिः सजूरादित्यैः सजूर्देवैर्भयो नादैरग्नयित्वा वैश्वानरायाश्विनाध्वर्जु साधयतामिह त्वा सजूर्ऋतुभिः सजूर्विधाभिः सजूर्विश्वैर्देवैः सजूर्देवैर्भयो नादैरग्नयित्वा वैश्वानरायाश्विनाध्वर्जु साधयतामिह त्वाम् प्राणं मे पाज्यपानं मे पाहि व्यानं मे पाहि चक्षुर्म उर्व्याविवाहि श्रोत्रं मे श्लोकय अपहा पिन्वौखधीर्जिन्वद्विपादव चतुष्पात्पाहि दिवो वृष्टिमेरय मूर्धव्ययः प्रजापतिश्छन्दः क्षत्रं वयो मयन्दन् छन्दो विष्टम्भुव्ययो धीपतिश्छन्दो विश्वकर्मव्ययः परमेष्ठिच्छन्दो वस्तुव्ययो विवलं छन्दो वृष्टिर्वयो विशालं छन्दः पुरुषो वयस्तन्द्रं छन्दो व्याघ्रोव्ययो नादृष्टं छन्दः सिग्गुहो वयश्छदिश्छन्दः पष्ठवाड्वयो बृहतिच्छन्द उक्षाव्ययः ककुप्छन्दरेखभो वयः सतो बृहतिच्छन्दो नड्वान्वयः पङ्क्तिश्छन्दो धेनुर्वयो जगतीच्छन्दस्त्र्यविर्वयस्त्रिष्टुप्छन्दो द्वितीयवाड्वयो विराट्छन्दः पञ्चाविर्वयो गायत्रीच्छन्दस्त्रिवत्सो वय उष्टिच्छन्दस्तुर्जवाड्वयो नुष्टुप्छन्दो लोकन्ता इन्द्रम् लोकं प्रणच्छिदरं प्रेणाधोऽसीदध्रुवत्वम्
इन्द्राग्नीत्वा बृहस्पतिरस्मिन्यो नावसीखदन्न ता अस्य सुददो हसः सोमग्श्रीणन्ति पृष्णयः जन्मन् देवानां विषस्त्रिह्वा रोचने दिवः इन्द्रं विश्वा अविवृधन् समुद्रव्यचसङ्गिरः रथीतमग्गुरथीनां भाजानग्गुसत्पतिं पतिम् इन्द्राग्नि अव्यथमानामिष्टकान्द्रिगुहतञ्जुवम् पृष्ठे नद्या वा पृथिवी अन्तरिक्षं च विबाधसे विश्वकर्मत्वा साधयत्वन्तरिक्षस्य पृष्ठे व्यचस्वतीं प्रथस्वतीमन्तरिक्षं गच्छान्तरिक्षं दृग्गुहान्तरिक्षं माहिगुसीः विश्वस्मै प्राणाय पानाय व्यानायोदानाय प्रतिष्ठायै चरित्राय वायुष्ट्वाभिपातु मज्जा स्वस्त्याच्छर्दिखाशन्तमेनतया देवतयांगिरसवध्रुवासीद राज्ञसि प्राची दिग्विराडसि दक्षिणादिक्सम्राडसि प्रतीची दिक्स्वराडस्युदीची दिगधिपत्न्यसि बृहती दिक विश्वकर्मत्वा साधयत्वन्तरिक्षस्य पृष्ठे ज्योतिघमतिम् विश्वस्मै प्राणाय पानाय व्यानाय विश्वं ज्योतिर्यच्छ वायुष्टेधिपतिस्तया देवतयांगिरसवध्रुवासीद नभश्च नभस्यश्च वारेहिकावृतु अग्नेरन्तःश्लेखो सिकल्पेदान्द्या वा पृथिवी कल्पन्तामाप ओषधयः कल्पन्तामग्नयः पृथङ्मज्यैष्ठ्याय सव्रताः जे अग्नयः समनसोऽन्तराद्या वा पृथिवी इमे वारेखिकावृतु अभिकल्पमाना इन्द्रमिव देवा अभिसंविशन्तु तया देवतयांगिरसवध्रुवे सीदतम् ईखश्चोर्जश्च शारदावृतु अग्नेरन्तःश्लेखो सिकल्पेदान्द्या वा पृथिवी कल्पन्तामाप ओषधयः कल्पन्तामग्नयः पृथङ्मज्यैष्ठ्याय सव्रताः जे अग्नयः समनसोऽन्तराद्या वा पृथिवी इमे शारदावृतु अभिकल्पमाना इन्द्रमिव देवा अभिसंविशन्तु तया देवतयांगिरसवध्रुवे सीदतम् आयुर्मे पाहि प्राणं मे पाज्यपानं मे पाहि व्यानं मे पाहि चक्षुर्मे पाहि श्रोत्रं मे पाहि वाचं मे पिन्वमनो मे जिन्वात्मानं मे पाहि ज्योतिर्मे यच्छ मच्छन्दः प्रमच्छन्दः प्रतिमच्छन्दो अश्रीवच्छन्दः पंक्तिच्छन्द उष्टिच्छन्दो बृहतिच्छन्दो नुष्टुप्छन्दो विराट्छन्दो गायत्रीच्छन्दस्त्रिष्टुप्छन्दो जगतीच्छन्दः पृथिवीच्छन्दोऽन्तरिक्षं छन्दोऽद्यौश्छन्दः समाश्छन्दो नक्षत्राणि छन्दो वाक्छन्दो मनश्छन्दः कृहिश्छन्दो हिरण्यं छन्दो गौश्छन्दो जाच्छन्दो श्वश्छन्दः अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवतादित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता मूर्धासिराड्ध्रुवासि धरुणा धर्त्र्यसि धरणी आयुघेत्वा व्रचसित्वा गृह्येत्वा क्षेमायत्वा जन्त्रीराड्यन्त्र्यसि जमनी ध्रुवासि धरित्री इखेत्वोर्जयित्वा रज्जयित्वा पोखायत्वा लोकन्ता इन्द्रम् लोकं प्रणच्छिद्रं प्रेणाधोऽसीदध्रुवत्वम् इन्द्राग्नीत्वा बृहस्पतिरस्मिन्यो नावसीखदन्न
ता अस्य सुददो हसः सोमगुश्रीडन्ति वृष्णयः जन्मन् देवानां विशस्त्रिख्वा रोचने दिवः इन्द्रं विश्वा अविवृधन् समुद्रव्यच सङ्गिरः रथितमग्गुरथीनां वाजानग्गुसत्पतिं पतिं आशुस्त्रिवृद्भन्तः पञ्चदशो व्योमा सप्तदशो दरुण एकविगूषः प्रतुर्तिरष्टादशस्तपो नवदशोऽभिवर्तः सविगूषो व्रचोद्वाविगूषः संवरणस्त्रयो विगूषो जोनिश्चतुर्विगूषो गर्भाः पञ्चविगूष ओजस्त्रिणवः क्रतुरेकत्रिगूषः प्रतिष्ठात्रयस्त्रिगूषो वृद्धस्य विष्ट पञ्चतुस्त्रिगूषो नागः खट्त्रिगूषो विवर्तुष्टा चत्वारिगूषो धृत्रं चतुष्टो महा अग्निर्भागोऽसि दीक्षाया आधिपत्यं ब्रह्मस्पृतं त्रिवृत्स्तोम इन्द्रस्य भागो शिविष्णोराधिपत्यं क्षत्रगुस्पृतं पञ्चदशस्तोमो नृचक्षसां भागोऽसि धातुराधिपत्यं जनित्रगुस्पृतगु सप्तदशस्तोमो मित्रस्य भागोऽसि वरुणस्याधिपत्यं दिवो वृष्टिर्वातस्पृत एकविगूषस्तो वसूनां भागोऽसि रुद्राणां माधिपत्यं चतुःपात्स्पृतं चतुर्विगूषस्तोम आदित्यानां भागोऽसि मरुदा माधिपत्यं गर्भास्पृताः पञ्चविगूषस्तोमोदित्यै भागोऽसि पूष्ण आधिपत्यमोजस्पृतन् त्रिणवस्तोमो देवस्य सवितृभागो सि बृहस्पतेराधिपत्यगु समीचीर्दिशस्पृताश्चतुष्टोमस्तोमो जवानां भागोऽस्य यवानामाधिपत्यं प्रजास्पृताश्चतुश्चत्वारिगु शस्तोमरेभूणां भागोऽसि विश्वेखान् देवानां माधिपत्यं भूतगुस्पृतं त्रयस्त्रिगुषस्तोमः सहश्च सहस्यश्च हैमन्तिकावृतु अग्नेरन्तः श्लेखो सिकल्पेतान्द्या वा पृथिवी कल्पन्तामाप ओखदयः कल्पन्तामग्नयः पृथं मम ज्येष्ठ्याय सभ्रताः जे अग्नयः समनसोऽन्तराद्या वा पृथिवी इमे हैमन्तिकावृतु अभिकल्पमाना इन्द्रमिव देवा अभिसंविशन्तु तया देवतयांगिरसुवध्रुवे सीदतम् एकयास्तुवत् प्रजा अधीयन्त प्रजापतिरधिपतिरासीत् तिस्रेभिरस्तुवत् ब्रह्मा सृज्यत ब्रह्मणस्पतिरधिपतिरासीत् पञ्चभिरस्तुवत् भूतान्यसृज्यन्त भूता नाम्पतिरधिपतिरासीत् सप्तभिरस्तुवत् सप्तरेखयो सृज्यन्त धाताधिपतिरासीन्नवभिरस्तुवत् पितरो सृज्यन्तादितिरधिपत्न्यासीदेकादशभिरस्तुवत् ऋतवो सृज्यन्तार्तवा अधिपतय आसंस्त्रयो दशभिरस्तुवत् मासा असृज्यन्त संवत्सरो धिपतिरासीत् पञ्चदशभिरस्तुवत् क्षत्रमसृज्यतेन्द्रोऽधिपतिरासीत् सप्तदशभिरस्तुवत् ग्राम्याः पशवो सृज्यन्त बृहस्पतिरधिपतिरासीन्नवदशभिरस्तुवत् शूद्रार्जा वसृज्येदामहोरात्रे अधिपत्नी आस्तामेकविगुषत्यास्तुवतै कशफाः पशवो सृज्यन्त वरुणोऽधिपतिरासीत् त्रयो विगुषत्यास्तुवत् क्षुद्राः पशवो सृज्यन्त पूषाधिपतिरासीत् पञ्चविगुषत्यास्तुवदारण्याः पशवो सृज्यन्त वायुरधिपतिरासीत् सप्तविगुषत्यास्तुवद्या वा पृथिवी व्यैदां वसवो रुद्रा आदित्या अनुव्यायंस्त एवाधिपतय आसन्नवविगुषत्यास्तुवत् वनस्पतयो सृज्यन्त सोमोऽधिपतिरासीदेकत्रिगुषतास्तुवत् प्रजा असृज्यन्त जवाश्च
यवाश्चाधिपतय आसंस्त्रयस्त्रिगुषतास्तुवत भूतान्यशम्यन् प्रजापतिः परमेष्ट्यधिपतिरासिल्लोकन्ता इन्द्रम् लोकं प्रेणच्छिद्रं प्रेणाधोऽसीदध्रुवत्वम् इन्द्राग्नित्वा बृहस्पतिरस्मिन्यो नावसीखदन्न ता अस्य सुददो हसः सोमग्श्रीणन्ति पृष्णयः जन्मन् देवानां विषस्त्रिह्वा रोचने दिवः इन्द्रं विश्वा अविवृधन् समुद्रव्य च सङ्गिरः रथितमग्गुरथीनां वाजानग्गुसत्पतिं पतिम् हरिः ॐ अग्ने जातान्न